यस्य वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो विषेभ्यो विषपतिभ्यश्च वो नमो नमो विरूपेभ्यो विषरूपेभ्यश्च वो नमो नमः सेनाभ्यासेनाभ्यश्च वो नमो नमो रतिभ्यो अरतेभ्यश्च वो नमो नमः चक्रियासंगीभ्यश्च वो नमो नमो मेभ्यो मृगेभ्यश्च वो नमस्तक्षभ्यो मृदकारिभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमो निखादेभ्यः मन्दिरेभ्यश्च वो नमो नमः शनिभ्यो मृगेभ्यश्च वो नमो नमः सभ्यासपतिभ्यश्च वो नमो नमो भवाय चन्द्राय नमः सर्वाय सुतये नमो निर्ग्रीवाय विकण्ठाय नमः कवर्धने विकेशाय नमः सहस्राक्षाय च शतधन्वने नमो गिरिशाय सुवीर्षाय नमो मीशमाय च एकमते च नमो वस्वाय च वामनाय च नमो बृहते च परखीयस्य च नमो मृदाय समृद्धे च नमो उग्राय च प्रथमाय नमः आश्वेजानिराय नमः शीर्याय शीभ्याय नमो उर्म्याय च वसुन्याय नमो नादयाय द्वीप्याय नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय नमो जगन्याय दुर्गाय नमः सोव्याय परिचयाय नमो जाम्याय क्षीर्याय नमः श्लोकाय च अवसान्याय नमः वर्जाय कल्याय नमः वन्याय च कल्याय नमः सर्वाय च प्रसुताय नमः सुगणाय च सुखाय नमः सूराय च अपभेदने च नमो बिल्बने च कवचने च नमो परमणे परुधरे नमः सुताय सुसेनाय नमो दन्तभ्याय च अनन्याय नमो धृष्णवे च प्रमसाय नमो निकंगणे च गतमते नमः कृष्णे खवे च धने नमः स्वायधाय सुधन्वे नमः सत्याय पत्याय नमः काट्याय निकाय नमः कुल्याय संसाय नमो नादियाय च संताय नमः कुप्याय च पट्याय नमो विद्याय च तप्याय नमो मेघाय विद्याय नमो बरख्याय च बरख्याय नमः वात्याय च रेघ्नाय नमः वास्तव्याय च वास्तवाय नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय नमः संगमेश वसुताय नमः ग्राय भीमाय नमः गिरिधाय गुरुदेवाय नमः अंतरे च नियसे नमः वृक्षेभ्यो ऋतेभ्यो नमः स्थाराय नमः संभवाय नमः भवाय नमः शंकराय नमः नमः शिवाय शिवतराय नमः पाठ्याय वाच्याय नमः पुत्रणाय चोदरणाय नमः तीर्थ्याय कुल्याय नमः सभ्याय वेनाय नमः शिखदाय प्रभाय नमः किंगुशिलाय क्षणाय नमः कमतने पुरस्ते नमः हिरण्याप्रपत्याय नमः प्रजाय कोशाय नमः सर्भ्याय नमः हृदयाय नमः नमः काट्याय कोशाय नमः सुख्याय नमः पागुं सभ्याय नमः रूप्याय चोलप्याय नमः उभ्याय सूर्याय नमः पर्णाय पर्णसदाय नमः गुरुमाणाय च विघ्नतेज नमः किन्दतेज प्रकिन्दतेज नमः एकुकृत्वदनुकृतवत्समो नमो नमो वाहाकृतेभ्यो देवानां हृदयेभ्यो नमो वचनतेभ्यो नमो वक्षणतेभ्यो नमो आनिर्यतेभ्यः द्रापयन्त संस्कृते दरिद्रतासां प्रजानां एकां पशूनां देवानुमोचनाय किञ्चनामता मारुद्राय तमसे कवर्धने शैलीराय परमरामे मते यथा समसधिपते चतुष्पदे विसंपुजं ग्रामे अस्मिन् नाथब्रह्मा जाते शिवा तनोः शिवा विश्वाहमेकजी शिवानतसे मेकजी तयानो परिणोतसे त्रिवर्ण प्रसेकसदमदकायो अवश्यरामगजतमुखमेन शोकायतनयाय।